क्षितौ 56 विषमधिक 50 उदके हुताशे 62 चतुरधिक 50 अनिले दिवि 32 मनसि च 64 मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् अविश्रान्तम् पत्युः गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृषदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। सुधा सिन्धोर्मध्ये सुरविटपि वाटीः परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवागारे मञ्चे परमशिव पर्यङ्क निलयाम् भजन्ति त्वाम् धन्याः कतिजन चिदानन्दलहरी।